सर्वे देवा देवी मुपतस्तु काशी त्वं महादेवी साब्रवीत अहम् ब्रह्मस्वरूपिणी मत्तः प्रकृते पुरुषात्मकं जगत शून्यं च शून्यं च अहमानन्दानानन्दो अहम् विज्ञाना विज्ञाने अहम् ब्रह्मा ब्रह्मणि वेदितव्ये अहम् पंचभूतान्य पंचभूतानि अहमखिलं जगत वेदोहम् वेदोहम् विद्याहम् विद्याहम् अजाहम् नजाहम् उदष्टोर्ध्वं च तिर्यक्चाहम् अहम् रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहम् मित्रावरुणा उभौ बिभर्मि अहमिन्द्राग्नि अहमश्विना उभौ अहम् सोमं त्वष्टारपूषणं भगं दधामि अहम् विष्णु मुरुक्रमं ब्रह्मानमत प्रजापतिं दधामि अहम् दधामि द्रविणं हविष्मते सुप्राव्ये ऊ यजमानाय सन्वते अहम् राष्ट्री संगम नीवसूनां चिकित्से प्रथमा यज्ञियानाम् अहम् सुवे पितरमस्य मूर्धन् मम योनेरप्सवान् तत्समुद्रे य एवं वेदा स देवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्ये महादेव्ये शिवाय सततन्नमः नमः प्रकृते भद्राये नियता प्रणतास्मतां तामग्निवर्णां तपसा ज्वलन्तीं विरोचनीं कर्मफलेषु ज्येष्ठां दुर्गा देवीं शरणप्रपद्यामहे सुरान्नाशयित्रे नमो नमः देवीं वाचमजनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्द्रेशमूरचन्दुहानाधेनर्वागस्मानुपसुष्टदयतु कालरात्रिं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरं सरस्वती मदीतिं दक्षदहितरं नमामः पावनां शिवां महालक्ष्मे च विद्महे सर्वशक्ते च धीमहि तन्नो देवीः प्रचोदयात् अदितिर्यह जनिष्ठ दक्षया दुहिता तव तं देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनि कमला वज्रपाणिर्गृहासा मातरिष्वा भ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुश्चेषा विश्वमातादिविद्योम एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेदा स शोकं तरति नमस्ते असु भगवते मातरस्मान् पाहि सर्वतः शेषाष्टौ वसवः शेषेकादश रुद्राः शेषा द्वादशादित्याः शेषा विश्वे देवा सोमपा असोमपाश्च शेषा यातुधाना असुरा रक्षंसि पिशाचा यक्षा सिद्धाः शेषा सत्वरजस्तमांसि शैषा ब्रह्मविष्णुरुद्ररूपिणी शैषा प्रजापतीन्द्रमनवः शैषा ग्रहनक्षत्रज्योतिषी कला काष्ठादिकालरूपिणी तामहं प्राणोमि नित्यं पापहरणीं देवीं भुक्तिमुक्तिप्रदायिनीं अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां व्यधिकारसंयुक्तं वितिहोत्रसमन्वितं अर्धेन्दुलसितं देव्याभीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतशुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाङ्मया ब्रह्मसुत्तस्मात् षष्ठं वाक्समन्वितं सूर्यवामश्रोत्र बिन्दुसंयुक्ताष्टतृतीयकः नारायणेन सम्मिश्रो वायुश्चाधरयुक्ततः विच्चेनवार्णकूर्णस्यान्महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातसूर्यसमप्रभां पाशाङ्कुशधरां स्तोम्यां वरदाभयमस्तकां त्रिनेत्रां रक्तवसनां भक्तकामदुधां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं
महादुर्गप्रशमनिं महाकारुण्यरूपिणीं यस्या स्वरूपं ब्रह्मा दजो न जयन्ति तस्माद्दुच्यते यज्ञेया यस्या अन्तो न लभ्यते तस्माद्दुच्यते अनन्ता यस्या लक्ष्यं नो अपलक्षते तस्माद्युच्यते अलक्षा यस्या जननं नोपलभ्यते तस्माद्दुच्यते अजा एकेव सर्वत्र वर्तते तस्माद्दुच्यते एका एकेव विश्वरूपिणी तस्माद्दुच्यते नैका अत एवोच्यते आज्ञेयानन्ता लक्षा जैका नेति मन्त्राणां मातृका देवीं शब्दानां ज्ञानरूपिणी ज्ञानिनां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा प्रकृतिता तां दुर्गां दुर्गमां देवीं दुराचार विघातिनीं नमामि भवभीतोऽहं संसारनवतारिणीं इदम् अथर्वशीर्षं योधीते स पञ्चार्थवशीर्षजपफलवाप्नोति इदमथर्वशीर्षं ज्ञात्वा योर्चा स्थापयति शतलक्षं प्रजप्त्वापि सो अर्चा सिद्धिं न वदन्ति तमष्टोत्तरं चास्य पुनश्चार्याविधिस्कृतः दशवारं पठेद्यस्तु सद्यपापे प्रमुच्यते महादुर्गा नितरति महादेव्या प्रसादतः सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातप्रयुञ्जानो अपापो भवति निशीथे तुर्यं संध्यायां ज्वत्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां ज्वत्वा देवासान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमाश्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेदा इत्युपनिषद्।